घोरकष्टोद्धरणस्तोत्र श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भावग्राह्यक्लेशहारीन् सुकीर्ते नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वन्नः प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापन्तापं व्याधिमाधी च दैन्यम् भीतिं क्लेशन् त्वं हराशुत्वदन्यं त्रातारन्नो वीक्षीशास्तजूर्ते घोराकष्टादुद्धरास्मा नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहिभुक्तिं च मुक्तिं भावासक्त्यं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या सश्रीदत्तप्रियो भवेत् इति सरस्वती विरचितम् घोरकष्टो धरणस्तोत्रं सम्पूर्णम्